रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः मंगलम् अहम् नमामि मातरम् गुरुम् नमामि सादरम् अहम् नमामि मातरम् गुरुम् नमामि सादरम् स्वयं पठामि सर्वदा प्रियं वदामि सर्वदा स्वयं पठामि सर्वदा प्रियं वदामि सर्वदा हितं करोमि सर्वदा शुभं करोमि सर्वदा हितं करोमि सर्वदा शुभं करोमि सर्वदा विभुं नमामि सादरं गुरुं नमामि सादरं विभुं नमामि सादरं गुरुं नमामि सादरं चलामि नीति सत्पथे चलामि नीति सत्पथे हरामि मातृभूव्यथां चलामि नीति सत्पथे हरामि मातृभूव्यथां दधामि साधुता व्रतं सृजामि कीर्ति सत्कथां दधामि साधुता व्रतं सृजामि कीर्ति सत्कथां प्रभुं नमामि सादरम् अहं नमामि मातरं प्रभुं नमामि सादरं अहं नमामि मातरं इच्छाराम द्विवेदी प्रणवः।